अस्यां EPG संस्कृतपाठशालायां भवतां सर्वेषां स्वागतम्। मम नाम दीक्षितपुष्पा अस्ति। अहं शासकीयमहाविद्यालयस्य संस्कृतविभागतः सेवानिवृत्ता। इदानीं कृदन्तविषये उच्यते। वेदे विशेषः यन्नोच्यते तल्लोके वेदे च समानमेव। यदत्र उच्यते स एव वेदे विशेषः इति अवगन्तव्यम्। इदानीं कृत्प्रत्ययानां विषये विशेषेण उच्यते। ये कृदन्तप्रयोगाः वेदे एव भवन्ति अथ च ये कृत्प्रत्ययाः वेदे एव भवन्ति त एव अस्मिन् व्याख्याने उच्यन्ते। ये नोच्यन्ते ते उभयत्र भवन्ति इति ज्ञेयम्। छन्दसि निष्टर्क्य देवहूय प्रणीयोन्नीयोच्छिष्य मर्यस्तर्याध्वर्य खन्य खान्य देवयज्ञा पृच्छप्रतिशिव्य ब्रह्मवाद्य भाव्यस्ताव्योपचाय्य प्रजानि। अस्मिन् सूत्रे ये शब्दाः उक्ताः तत्र यत् कार्यं लक्षणेन अनुपन्नं तत्सर्वं निपातनात् सिद्धम् इति ज्ञेयम्। निष्टर्क्यादीनि अस्मिन् सूत्रे पठिताः निष्टर्क्यादयः शब्दाः वेदे निपातनात् सिद्धाः भवन्ति। छन्दसि वनसनरक्षिमथाम् अनेन सूत्रेण कर्मणि उपपदे एभ्यः धातुभ्यः इन् प्रत्ययो भवति। छन्दसि वेदविषये ब्रह्मवनिं त्वा क्षत्रवनिं गोसनिं वाचमुदेयं यौ पक्षिरक्षी श्वानौ हविर्मथीनाम् इत्यादयः प्रयोगाः इन् प्रत्ययान्ताः वेदे भवन्ति। छन्दसि सः छन्दसि विषये सहेर् धातोः सुबन्ते उपपदे ण्वी प्रत्ययो भवति। तुराशाट् सहे साजस्सः इत्यनेन शत्वं भवति। अन्येषापि दृश्यते इत्यनेन दीर्घः। वहश्च वहेर् धातोः छन्दसि विषये सुबन्त उपपदे ण्वी प्रत्ययो भवति। पृष्ठवाट् द्वितीयवाट् इति। कव्य पुरीश पुरीष्येषु युट् एतेषु उपपदेषु छन्दसि विषये वहेर् धातोः युट् प्रत्ययो भवति। कव्यवाहनः पितॄणां पुरीष्यवाहनः पुरीशवाहनः इत्यादयः प्रयोगाः युट् प्रत्ययान्ताः अनेन सिद्ध्यन्ति। हव्येनन्तः पादं हव्यशब्दे उपपदे वहेर् धातोः छन्दसि विषये युट् प्रत्ययो भवति। अनन्तः पादं चेत् वहिर्वर्तते। अग्निश्च हव्यवाहनः जन सन खन क्रम गमो विट् छन्दसि उपसर्गे सुपि इति वर्तते। एभ्यः धातुभ्यः छन्दसि विषये विट् प्रत्ययो भवति। अप्सु उत्पद्यते अब्जाः। यदा विट् प्रत्ययो भवति तत्र विड्वनोरनुनासिकः स्यात्। अनेन सूत्रेण आत् आदेशः भवति। अप्सु उत्पद्यते अब्जाः। यत्र विट् प्रत्ययो भवति तत्र विड्वनोरनुनासिकः स्यात् इत्यनेन सूत्रेण अनुनासिकस्य स्थाने आत् आदेशो विधीयते। अप्सु उत्पद्यते अब्जाः जनधातोः विट् प्रत्यये कृते अनुनासिकस्य स्थाने आत्वे अब्जाः इति प्रयोगः सिद्ध्यति। गोषु उत्पद्यते गोजाः। गाः सनति गोषाः। बिसानि खनति बिसखाः। कूपं खनति कूपखाः। दधिक्रामति दधिक्राः। अग्रे गच्छति अग्रेगाः इत्यादयः प्रयोगाः विट् प्रत्यये छन्दसि विषये सिद्ध्यन्ति। मन्त्रे वहोक्थशस् पुरोडाशो ण्विन् एभ्यः ण्विन् प्रत्ययो भवति छन्दसि विषये। श्वेता एनं वहन्ति इति श्वेतवाः। अत्र वार्तिकं वर्तते श्वेतवहादीनां दस् पदश्चेति वक्तव्यं। यत्र पदत्वं भवति तत्र ण्विन् इत्यस्य अपवादः दस् प्रत्ययो विधीयते। दस् प्रत्यये दित्वात् टेर् लोपः भवति। वह धातोः टेर् लोपे कृते श्वेतवाः इति प्रयोगः सिद्ध्यति। श्वेता एनं वहन्ति इति श्वेतवाः इन्द्रः। उक्थानि शंसति उक्थैर्वा शंसति उक्थशाः यजमानः। पुरोदाशन्त एनं पुरोडाः। यत्र पदत्वं भावी तत्र दस् प्रत्ययो भवति। श्वेतवोभुः इत्यत्रापि श्वेतवाः इत्यत्र सुप्तिङन्तम् इत्यनेन पदत्वं। श्वेतवोभुः इत्यत्र स्वादिष्वसर्वनामस्थाने इत्यनेन पदत्वं। यत्र पदत्वं भावी तत्र ण्विन् प्रत्ययस्य अपवादः दस् विधीयते। छन्दसि विषये अवे यजः अव उपपदे यज धातोः ण्विन् प्रत्ययो भवति। त्वं यज्ञे वरुणस्य अवया असि। अवे उपपदे यज धातोः ण्विन् प्रत्ययो भवति।
यत्र पदत्वं भावी तत्र डस्। त्वं यज्ञे वरुणस्य अवया असि। विजुपे छन्दसि उप उपपदे यजेर् धातोः छन्दसि विषये विच् प्रत्ययो भवति। उपयग्भिरूर्ध्वं वहन्ति। उपयक्त्वं यज् धातोः विक् प्रत्ययः। आतो मनिन् क्वनिप् वनिपश्च। छन्दसि इति वर्तते, सुपि उपसर्गे अपि अत्र वर्तते। आकारान्तेभ्यः धातुभ्यः सुपि उपपदे छन्दसि विषये मनिन् क्वनिप् वनिप् विच् एते प्रत्ययाः भवन्ति। मनिन् अश्वत्थाम, क्वनिप् सुधीवा सुपीवा, वनिप् भूरिदावा घृतपावा, विच् प्रत्यये कीलालपाः इति। कीलालपाः शुभं याः इत्यादयः। बहुलं छन्दसि अनेन सूत्रेण नियमात् अप्राप्तः क्विप् प्रत्ययः छन्दसि विषये उपपदान्तरेषु अपि विधीयते। हन्तेर् धातोः। मातृहा सप्तमं नरकं प्रविशेत्। पितृहा न च भवति मातृघातः पितृघातः इति। मंत्रे वृषेश पच मन विद भूवीरा उदात्तः। एभ्यः धातुभ्यः मंत्रे विषये क्तिन् प्रत्ययो विधीयते। क्तिन् प्रत्ययस्तु सामान्येन विहितः, स्त्रियां क्तिन् इत्यनेन सूत्रेण अनेन उदात्तत्वं विधीयते। इष इष्टिः, पच पक्तिः, मन मतिः, विद वित्तिः, भू भूतिः, वी वीतिः, रा रातिः। अयं क्तिन् प्रत्ययः स्त्रियां क्तिन् इत्यनेन सामान्येन विहितः एव, तस्य उदात्तत्वम् अनेन विधीयते छन्दसि। छन्दसि गत्यर्थेभ्यः। गत्यर्थेभ्यः धातुभ्यः छन्दसि विषये युच् प्रत्ययो विधीयते। सूपसदनो अग्निः। शद्रि धातोः युच् प्रत्ययः सूपसदनः इति। अन्येभ्योऽपि दृश्यते। अन्येभ्योऽपि धातुभ्यः छन्दसि विषये युच् प्रत्ययो दृश्यते। अकृणोत् ब्रह्मणे गाम्। सुदोहनाम् अकृणोत् ब्रह्मणे गाम्। सुवेदनाम् अकृणोः ब्रह्मणे गाम् इत्यत्र छन्दसि विषये गत्यर्थ धातोः युच् प्रत्ययो भवति। इमे प्रत्ययाः ये उच्यन्ते ते छन्दसि विषये एव भवन्ति, न लोके। यन्नोच्यते तत् लोकेऽपि भवति, वेदेऽपि भवति इति अवगन्तव्यं विशेषेण। अग्रे ये प्रत्ययाः उच्यन्ते ते वेदे एव। तुमर्थे से, सेन से, सेन् क्षे, कसे नध्यै अध्ययन्, कध्यै कध्यैन्, शध्यै शध्यैन्, तवै तवें तवेनः। इमे प्रत्ययाः तुमर्थे, तुम प्रत्ययस्य योऽर्थः, तस्मिन् अर्थे इमे प्रत्ययाः छन्दसि विषये भवन्ति। तुम प्रत्ययस्य कोऽर्थः, यस्य प्रत्ययः अनिर्दिष्टार्थाः प्रत्ययाः स्वार्थे भवन्ति इति न्यायः। यस्य प्रत्ययस्य अर्थः नोच्यते सः प्रत्ययः भावे भवति। भावश्च धात्वर्थः। अतः तुम प्रत्ययस्य अर्थः भावः, तस्मिन्नेव अर्थे इमे प्रत्ययाः छन्दसि विषये भवन्ति। इमे प्रत्ययाः सन्ति से वृक्षेरायः। वच धातोः से प्रत्यये वक्षेरायः। वच धातोः से प्रत्यये वक्षे। सेन् तावामेषे रथानाम्। युन धातोः से प्रत्ययः। से सेन् इत्यनयोर् मध्ये वर्तते को विशेषः। वक्षे अथ च एषे। उभयत्र से इति शिष्यते, किन्तु सेन् प्रत्ययः नकारस्य संज्ञा अत्र भवति, अतः नित्वात् अत्र नित्यादे नित्यम् इति आद्युदात्तः भवति। अन्यत्र प्रत्ययस्य अन्तोदात्तत्वम्। से वक्षेरायः। सेन् तावामेषे रथानाम्। असे असेन् कृत्वे दक्षाय जीवसे। क्षे कसेन् प्रेषे भगाय श्रियसे। अध्यै अध्ययन् काममुपचारयध्यै। अत्र विशेषः वर्तते, यत्र निद् भवति तत्र आद्युदात्तस्वरौ भवति। कध्यै इन्द्राग्नि आहुवध्यै। अत्र कध्यै इति प्रत्ययः कित्। कित्वात् किङिति च गुणनिषेधे सति अचिष् धातुभ्रुवाम् इत्यनेन उवङ्गादेशो भवति आहुवध्यै। एवं कध्यैन् अत्र उदाहरणं वर्तते श्रियध्यै। श्री धातोः कध्यैन् प्रत्यये गुणनिषेधे सति इयङ्गादेशे श्रियध्यै इति प्रयोगः सिद्ध्यति। शध्यै शध्यैन् इमौ प्रत्ययौ शितौ। शित्वात् तिंशत्सार्धातुकम् इत्यनेन
अनयोः सार्वधातुक संज्ञा भवति। अथ च षित्वात् पाघ्राधमा इत्यनेन सूत्रेण पा धातोः स्थाने पिबादेशो अथ च शध्यै शध्यैन इत्यत्र शकारस्य इत्संज्ञात्वात् अनयोः प्रत्ययोः सार्वधातुक संज्ञा विधीयते। षित्वात् सार्वधातुक संज्ञायां कर्तरि शप् इत्यनेन शप् भवति। ततश्च षित्वात् पाघ्राधमा इत्यनेन सूत्रेण पा धातोः स्थाने पिबादेशो विधीयते। अतो गुणे इत्यनेन पररूपे पिबध्यै इति रूपं सिद्ध्यति। वायवे पिबध्यै सह मादयध्यै प्रक्रिया तो सैव वर्तते। या प्रक्रिया सिद्धान्तकौमुद्यां पठिता तयैव प्रक्रियया इमे सर्वे वैदिकप्रयोगाः सिद्ध्यन्ति। अतः वैदिकप्रक्रिया इति नाम्नी न वर्तते काचन प्रक्रिया। अतः वैदिकप्रक्रिया इति नाम एव असंगतं वर्तते। तवै सोममिन्द्राय पातवै तवे दशमे मासि सूतवे तवेन स्वरदेवेषु गन्तवे कर्तवे हर्तवे इमे प्रत्ययाः वेदे एव भवन्ति। तुमुन् प्रत्ययस्य योऽर्थः तस्मिन् एव अर्थे येषां प्रत्ययानां प्रयोगः वेदे लभ्यते। लोके इमे प्रत्ययाः न प्रयुज्यन्ते किन्तु तुमुन् प्रत्ययः उभयत्र प्रयुज्यते। पातुं दातुम् इत्यादयः प्रयोगाः वेदेपि भवन्ति लोके भी भवन्ति किन्तु गन्तवे कर्तवे हर्तवे इमे प्रयोगाः वेदे एव भवन्ति न लोके। अयं विशेषः वर्तते लोकवेदयोर्मध्ये। प्रयैरोहिष्यै अव्यथिष्यै इत्येते शब्दाः छन्दसि विषये निपात्यन्ते। दृशे विख्ये च इत्येतौ शब्दौ छन्दसि विषये निपात्येते। शकि णमुल् कमुलौ शक्नोतौ धातौ उपपदे छन्दसि विषये तुमर्थे णमुल् कमुल् इत्येतौ प्रत्ययौ भवतः। अग्निं वै देवा विभाजं न शक्नुवन् अपलुम्पं न शक्नोत्। णमुल् इति णित् कमुल् इति कित्। णमुल् कमुलौ कस्मिन् अर्थे णमुल् कमुलौ इत्येतौ प्रत्ययौ तुमर्थे भवतः। तुम प्रत्ययः उभयत्र प्रयुज्यते किन्तु णमुल् कमुल् इत्येतौ प्रत्ययौ शकि उपपदे शकि धातोः उपपदे वेदे एव प्रयुज्येते। ईश्वरे तोसुन् कसुनौ ईश्वर शब्दे उपपदे छन्दसि विषये तुमर्थे धातोः तोसुन् कसुन् प्रत्ययौ भवतः। ईश्वरोऽभिचरतोः अभिचरितुम् इति लोके अभिचरितोः इति वेदे। ईश्वरो विलिखः कसुन् प्रत्यये ईश्वरो विलिखः इति वेदे विलेखितुम् इति लोके। कृत्यार्थे तवै केन केन्यत्वनः कृत्य प्रत्ययस्य अर्थः वर्तते भावः कर्म च। भावकर्मणोः कृत्य प्रत्ययाः भवन्ति। तस्मिन् विषये तस्मिन् कृत्यार्थे छन्दसि विषये तवै केन केन्यत्वन् इत्येते प्रत्ययाः वेदे भवन्ति। कृत्य प्रत्ययस्य भावकर्मणोः कृत्य प्रत्ययाः भवन्ति। कृत्य प्रत्ययस्य ये अर्थाः तस्मिन्नेव अर्थे छन्दसि विषये तवै केन केन्यत्वन् इमे प्रत्ययाः भवन्ति। तत तवै अन्वेतवै लोके अन्वेतव्यं। परिधातवै लोके परिधातव्यं। परिस्तरितवै लोके परिस्तरितव्यं। केन नावगाहे लोके नावगाहितव्यं। केन्य दिदृक्षेण्यः शुश्रूषेण्यः लोके दिदृक्षितव्यं शुश्रूषितव्यं। त्वन् कर्त्वं हविः कर्तव्यम् इति लोके। अवचक्षे च चक्षुङः धातोः एष प्रत्ययः वेदे निपात्यते। रिपुणा नावचक्षे भावलक्षणे स्थेन वदि चरि हु तमि जनिभ्यस्तोसुन्। भावलक्षणे अर्थे एभ्यः धातुभ्यः तोसिन् प्रत्ययो भवति तुमर्थे। आसंस्थातोर्वेद्यां शेरते। पुरा सूर्यस्य उदेतोः आधेयः। पुरा वत्सानाम् अपाकर्तोः। पुरा प्रचरितो अग्निध्रिये होतव्यम्। आतमितोः आसीत्। आविजनितोः संभवामेति इत्येते प्रयोगाः इत्येते प्रत्ययाः तुमर्थे एभ्यः धातुभ्यः छन्दसि विषये भवन्ति न लोके। स्त्रीपितृदोः धात्वोः भावलक्षणे वर्तमानयोः कसुन् प्रत्ययो भवति छन्दसि विषये। पुरा क्रूरस्य विसृपो विरप्शिन्। पुरा जत्रुभ्य आत्रिदः। इमे वेदे विशेषकृत प्रत्ययाः उक्ताः। इदानीं
विशेषकार्याणि कृत्प्रत्यये सति यानि भवन्ति तानि उच्यन्ते। आदौ णिलोपविषये उच्यते। जनिता मंत्रे णेरनिति इत्यनेन सूत्रेण अनिदादौ आधातुके प्रत्यये णेर्लोपो विधीयते। जनिता इत्यत्र त्रिच् प्रत्ययः सेच् भवति। तत्र सेच् त्रिच् प्रत्यये णेः लोपो न प्राप्नोति। स च लोपः जनिता मंत्रे इत्यनेन छन्दसि विषये विधीयते। यो न पिता जनिता लोके जनयिता इत्येव सिद्ध्यति। तत्र णेः लोपो न भवति। तेन सार्धातुक आर्धातुक्यो इत्यनेन गुणे अयादेशे कृते जनयिता इति प्रयोगः एव लोके सिद्ध्यति। किन्तु वेदे णेर्लोपे जनिता इत्यपि प्रयोगः भवति। शमिता यज्ञे अयं प्रयोगः शमिता इति वेदे सिद्ध्यति, लोके न सिद्ध्यति। अत्र इडादौ त्रिचि णिलोपो निपात्यते। अग्रे निष्ठायाम् इडागम विषयकम् उच्यते। ऋ भरेश्छन्दसि भरते धातो निष्ठायां ऋ इति आदेशो भवति। हृतस्य चाहृतस्य च अहृतमसि हविर्धानं व्री कौटिल्ये इत्ययं धातुः तस्य स्थाने ऋ इति आदेशो विधीयते छन्दसि विषये। अपरिहृताश्च अत्र ऋ व्री इत्यस्य स्थाने यः ऋ आदेशः विहितः तस्य निषेधः तस्य अभावः अत्र विधीयते। अपरिहृताश्च सोमे भरितः सोमे अर्थे भरितः इति प्रयोगः निपात्यते। अग्रे निष्ठानत्व विषये उच्यते। रदाभ्यां निष्ठातो न पूर्वस्य चदः इत्यत आरभ्य अष्टमाध्याये द्वितीये पादे अष्टाध्याय्यां निष्ठानत्वं विधीयते। तस्य इमे अपवादाः छन्दसि विषये उच्यन्ते। नसत् निषत् अनुत् प्रतूर्त सूर्त गूर्तानि छन्दसि। अत्र रदाभ्यां निष्ठातो न पूर्वस्य चदः इत्यनेन प्राप्तं निष्ठानत्वं निषिध्यते। तत्र निषत्तं नसत् इति वेदे असन्नम् इति लोके, निषत् इति वेदे निषण्णम् इति लोके, अनुत्त इति वेदे अनुन्नम् इति लोके, तुर्वी धातो तूर्णम् इति लोके तूर्तम् इति नसत् निषत् अनुत्त प्रतूर्त सूर्त गूर्तानि छन्दसि। अत्र रदाभ्यां निष्ठातो न पूर्वस्य च दः इत्यनेन सूत्रेण निष्ठातकारस्य स्थाने यः नकारादेशः प्राप्नोति सः अत्र न भवति छन्दसि विषये। अग्रे निष्ठायां निपातनानि उच्यन्ते। ग्रसितस्कभित स्तभित उत्तभित चत्तविकस्ता विशस्त्री शंस्त्री शास्त्री तरुत्री तरूत्री वरुत्री वरूत्री वरूत्री रुज्ज्वलिति क्षरिति क्षमिति वमिति अमिति इति च। एते 18 प्रयोगाः 18 शब्दाः अत्र सूत्रे उच्यन्ते। क्वचित् क्षमिति इत्यपि लभ्यते। तत्र 29 प्रयोगाः भवन्ति। एते शब्दाः छन्दसि विषये निपात्यन्ते। तत्र केचन क्तान्ताः कृदन्ताः केचन च क्षरिति अमिति वमिति इत्यादयः शब्दाः तिङन्ताः अपि सन्ति। एते छन्दसि विषये निपात्यन्ते। सुधित वसुधित नेमधित धिष्व धिषीय च। सुधित वसुधित नेमधित इमे क्तान्ताः धिष्व इति लोदन्तः धिषीय इति आशीर्लिङन्तः। इमे शब्दाः वेदे निपात्यन्ते। अपस्पृधेथा मानृचु रादृहुश्चिच्युषे तित्याजश्राताः श्रुतमाशीराशीर्ताः। अपस्पृधेताम् इति लङ्लकारे उक्तम्। आनृचुः आनृहुः इति लिड्लकारे उक्तम्। आनृचुः इति वेदे आनर्चुः इति लोके, आनृहुः इति लिड्लकारे वेदे आनर्हुः इति लोके। तत्याज इति लोके तित्याज इति वेदे। एवं श्राता श्रुतमाशीरार्ताः इमे प्रयोगाः अपि वेदे निपात्यन्ते छन्दसि विषये। अग्रे क्त्वी ल्यपि च विशेषाः उच्यन्ते। समासे नय पूर्वे क्तो ल्यप् इत्यनेन समासे क्त्वा प्रत्ययस्य स्थाने ल्यबादेशो विधीयते लोके। क्त्वापिच्छन्दस् इत्यनेन सूत्रेण छन्दस् विषये क्त्वा प्रत्ययस्य स्थाने
क्त्वा अपि भवति, क्वचित् ल्यप् भवति, क्वचित् ल्यप् न भवति। कृष्णवासो यजमानं परिधापयित्वा प्रत्यञ्चमर्कं प्रत्यर्पयित्वा क्वचित् ल्यप् भवति, क्वचित् ल्यप् अपि भवति, उद्धृत्य जुहोति। उद्धृत्य इत्यत्र ल्यप्, परिधापयित्वा इत्यत्र क्त्वा प्रत्ययस्य स्थाने क्त्वा अपि, क्त्वापि छन्दसि इत्यनेन सूत्रेण। क्तो यक् इत्यनेन सूत्रेण क्त्वा प्रत्ययस्य यगागमो भवति। अयं नास्ति आदेशः, अयम् आगमः। लोके दत्त्वा, वेदे दत्त्वाय, दत्त्वाय सविता धियः, दत्त्वा इत्यस्य स्थाने दत्त्वाय, अयं प्रयोगः वेदे यगागमे सति लभ्यते। इष्ट्वीनमिति च, इष्ट्वीनम् इत्ययं शब्दः वेदे निपात्यते। इष्ट्वीनं देवान्, इष्ट्वा इत्यस्य स्थाने इष्ट्वीनम् इति वेदे छन्दसि विषये। स्नात्व्यादयश्च, स्नात्वी इत्यादयः शब्दाः छन्दसि विषये निपात्यन्ते। स्नात्वी मलादिव, पीत्वी सोमस्य ववृधे। स्नात्वा पीत्वा इति लोके, स्नात्वी पीत्वी इति वेदे। विभाषा छन्दसि, अत्र जहातेश्चक्त्वी इति अनुवर्तते। क्त्वा प्रत्यये परतः ओहाक् त्यागे इत्येतस्य धातोः स्थाने हि इति आदेशो भवति, हित्वा। किन्तु विभाषा छन्दसि इत्यनेन हा धातोः स्थाने विकल्पेन हि इति आदेशो भवति, तदा तत्र हात्वा हित्वा उभयं भवति। हित्वा शरीरं यातव्यं हात्वा वा, अत्र हि आदेशः विकल्प्यते। युप्लुवोर् दीर्घश्छन्दसि, यु धातुः प्लु धातुः, अनयोः दीर्घो भवति ल्यप् प्रत्यये। दान्त्यनुपूर्व्य, युप्लुवोर् दीर्घश्छन्दसि, यु धातोः प्लु धातोश्च दीर्घो भवति छन्दसि विषये ल्यप् प्रत्यये परतः। तर्हि वियूय परिप्लूय इति प्रयोगौ सिद्ध्यतः। लोके ह्रस्वस्य पिति कृति तुक् इति वियुत्य परिप्लुत्य इति रूपं भवति, किन्तु वेदे अनेन सूत्रेण दीर्घे सति वियूय परिप्लूय इति सिद्ध्यतः। साढ्यै साढ्वा साढ्येति निगमे। सहि वहो रोदवनस्य इत्यनेन सूत्रेण सः धातोः अकारस्य स्थाने ओकारादेशो भवति ढलोपे सति। तेन तत्र सोढ्वा सोढ्वा इत्यादयः शब्दाः सिद्ध्यन्ति, किन्तु वेदे सोढ्वा इत्यस्य स्थाने साढ्वा, सोढा इत्यस्य स्थाने साढा, अथ च साढ्यै इमे शब्दाः वेदे भवन्ति, न तु लोके। अथ च क्वसु प्रत्यये सनिं सनिंस सनिवांसम् इति निपात्यते। क्वसु प्रत्यये दाश्वान् साह्वान् मीढ्वांश्च इमे शब्दाः अपि क्वसु प्रत्यये वेदे निपात्यन्ते। अथ च तुजादीनां दीर्घो अभ्यासस्य इत्यनेन कानस् प्रत्यये तू तुजानः मा महानः इत्यादयः अपि शब्दाः वेदे निपात्यन्ते। अनेन तुजादीनां दीर्घो अभ्यासस्य इत्यनेन सूत्रेण इति कृदन्त विषये ये विशेषाः सन्ति वेदे ते अत्र उक्ताः। अत्र संक्षेपः प्रस्तूयते। अत्र कृदन्त प्रकरणे आदौ विशेषकृत प्रत्ययाः उक्ताः। ये कृत प्रत्ययाः वेदे भवन्ति, न लोके। अनन्तरं कृत्सु प्रत्ययेषु वेदे यद् विशेषकार्यं भवति, अंगकार्यं वा नत्वकार्यं वा अन्यत् किमपि कार्यं यद् भवति कृत्सु प्रत्ययेषु वेदे विशेषेण तत् कार्यम् उक्तं। यथा णिलोपः, नत्वं, दीर्घः इत्यादीनि च कार्याणि अत्र उक्तानि। अन्ते निपातनेन ये शब्दाः सिद्ध्यन्ति ते शब्दाः उक्ताः इति कृत्प्रत्ययकृते वेदे विशेषः अस्मिन् व्याख्याने उक्तः इत्यलं।